अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। धत्ते शोभां हरिमरकते धत्ते शोभां हरिमरकते धत्ते शोभां हरिमरकते धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तावकी मूर्तिराद्या ध्वनि तावकी मूर्तिराद्या तावकी मूर्तिराद्या धत्ते शोभां हरिमरकते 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 तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरनता तन्वी तुङ्गस्तनभरनता तन्वी तुङ्गस्तनभरनता तन्वी तुङ्गस्तनभरनता तप्तचाम्बूनदाभा तप्तजाम्बूनदाभा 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 तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्याङ्गच्छन्त्युदयविलयैः यस्याङ्गच्छन्त्युदयविलनैः विलयैः यस्यागच्छन्त्युदयविलयैः 2 नंबर करो 1 नंबर करो क्यों बड़ा है विलयैः बंदी कर दो ना। नित्यमानंद सिंधौ नित्यमानंद सिंधौ नित्यमानंद सिंधौ नित्यमानंद सिंधौ तन्वी ना यस्यां गच्छन्त्युदयविलयैर्नित्यमानंद सिंधौ यस्यां गच्छन्त्युदयविलयैर्नित्यमानंद सिंधौ यस्यां गच्छन्त्युदयविलयैर्नित्यमानंद सिंधौ यस्यां गच्छन्त्युदयविलयैर्नित्यमानंद सिंधौ इच्छावेगोल्लसित हरिहर लहरी इच्छावेगोल्लसित लहरी लसित लहरी इच्छावेगोल्लसित लहरी इच्छावेगोल्लसित लहरी विभ्रमं व्यक्तयस्ते विभ्रमं व्यक्तयस्ते विभ्रमं व्यक्तयस्ते विभ्रमं व्यक्तयस्ते इच्छावेगोल्लसित लहरी विभ्रमं व्यक्तयस्ते इच्छावेगोल्लसित लहरी विभ्रमं व्यक्तयस्ते इच्छावेगोल्लसित लहरी विभ्रमं व्यक्तयस्ते इच्छावेगोल्लसित लहरी विभ्रमं व्यक्तयस्ते यस्यां गच्छन्त्युदयविलयैर्नित्यमानंद सिंधौ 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 इच्छावेगोल्लसित लहरी विभ्रमं व्यक्तयस्ते धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा
यस्याङ्गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते दत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्याङ्गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्याङ्गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्याङ्गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलम् आसंसारं विततमखिलम् आसंसारं विततमखिलम् आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः वाङ्मयं यद्विभूतिः वाङ्मयं यद्विभूतिः वाङ्मयं यद्विभूतिः आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः यद्भ्रूभङ्गात् कुसुमधनुषः यद्भ्रूभङ्गात् कुसुमधनुषः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मे रुधन्वा किं करो मे रुधन्वा किं करो मे रुधन्वा किं करो मे रुधन्वा यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मे रुधन्वा यद्भ्रूभङ्गात् कुसुमधनुषः किं करो मे रुधन्वा यद्भ्रूभङ्गात् कुसुमधनुषः किं करो मे रुधन्वा यद्भ्रूभङ्गात् कुसुमधनुषः किं करो मे रुधन्वा यस्यां नित्यं नयनशतकैः यस्यां नित्यं नयनशतकैः यस्यां नित्यं नयनशतकैः यस्यां नित्यं नयनशतकैः एकलक्ष्यो महेन्द्रः एकलक्ष्यो महेन्द्रः एकलक्ष्यो महेन्द्रः एकलक्ष्यो महेन्द्रः यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ पद्मे तासां परिणतिरसौ पद्मे तासां परिणतिरसौ पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः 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 पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः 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 पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मे रुधन्वा यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः
आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्यां गच्छन्त्युदयविलने नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णां अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वां अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वाम् उत्थितां त्वाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वाम् अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वाम् अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वाम् अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वाम् पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लृप्तारम्भाः कनककलशैः
क्लुप्तारम्भाः कनककलशैः अभ्यषिञ्चन् गजेन्द्राः अभ्यषिञ्चन् गजेन्द्राः अभ्यषिञ्चन् गजेन्द्राः अभ्यषिञ्चन् गजेन्द्राः क्लृप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लृप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः पुष्पासारस्थगितभुवनैः पुष्कलावा पुष्कलावर्तकाद्यैः पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लृप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्यां गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावले लेशैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः आलोक्य त्वाममृतसहजे आलोक्य त्वाममृतसहजे आलोक्य त्वाममृतसहजे आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थां विष्णुवक्षस्थलस्थाम् आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थाम् आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थाम् आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थाम् आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थाम् शापाक्रान्ताः शरणमगमन् शापाक्रान्ताः शरणमगमन् शापाक्रान्ताः शरणमगमन् शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः सावरोधाः सुरेन्द्राः सावरोधाः सुरेन्द्राः सावरोधाः सुरेन्द्राः शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः
शापाक्रान्ताः शरणं शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थां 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 शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लब्ध्वा भूयस्त्रिभुवनमिदं लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः लक्षितं त्वत्कटाक्षैः Very good. लक्षितं त्वत्कटाक्षैः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति सम्पदं निर्विशन्ति सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः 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 सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थां शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थां शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थां शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति आर्तत्राणव्रतिभिरमृता आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः
अम्भोजानामुषसि मिषताम् अम्भोजानामुषसि मिषताम् अम्भोजानामुषसि मिषताम् अम्भोजानामुषसि मिषताम् अन्तरङ्गैरपाङ्गैः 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 अम्भोजानामुषसि मिषतामन्तरङ्गैरपाङ्गैः अम्भोजानामुषसि मिषताम् अन्तरङ्गैरपाङ्गैः अम्भोजानाम् उषसि मिषताम् अन्तरङ्गैरपाङ्गैः अम्भोजानामुषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्यां दिशि विहरते यस्यां दिशि विहरते यस्यां दिशि विहरते यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया देवि दृष्टिस्त्वदीया देवि दृष्टिस्त्वदीया देवि दृष्टिस्त्वदीया यस्यां दिशि विहरते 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 देवि दृष्टिस्त्वदीया तस्याम् अहमहमिकां तन्वते सम्पदोघाः तस्याम् अहमहमिकां तन्वते सम्पदोघाः तस्याम् अहमहमिकां तन्वते सम्पदोघाः तस्याम् अहमहमिकां तन्वते सम्पदोघाः आर्तत्र यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यामहमहमिकां तन्वते सम्पदोघाः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्याम् अहमहमिकां तन्वते सम्पदोघाः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्याम् अहमहमिकां तन्वते सम्पदोघाः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्याम् अहमहमिकां तन्वते सम्पदोघाः आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः अम्भोजानामुषसि मिषतामन्तरङ्गैरपाङ्गैः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यामहमहमिकां तन्वते सम्पदोघाः आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः अम्भोजानाम् उषसि मिषतामन्तरङ्गैरपाङ्गैः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्याम् अहमहमिकां तन्वते सम्पदोघाः आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः अम्भोजानामुषसि मिषतामन्तरङ्गैरपाङ्गैः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्याम् अहमहमिकां तन्वते सम्पदोघाः धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्याङ्गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेक्षैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतं सुधा सम्प्लवादुत्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः आलोक्य त्वाम्
अमृतसहजे विष्णुवक्षस्थलस्थां शापक्रान्ताः शरणमगमन् सवरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति व्रतिभिरमृता सारनीलाम्बुवाहैः अम्भोजानाम् उशतिमिषतामन्तरङ्गपाङ्गैः यस्यां दिशि विहरते देवि तस्याम् अहमहमिकां तन्वते सम्पदोघाः। योगारम्भस्त्वरितमनसो युष्मदैकान्त्ययुक्तं योगारम्भस्त्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां योगारम्भस्त्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहात् अम्बरादम्बुधेर्वा तेषां भूमेर्धनपतिगृहादम्बरादम्बुधेर्वा धारा नित्या धारा निर्यान्त्यधिकमधिकम् वाञ्छितानां वसूनां धारा निर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां तेषां भूमेर्धनपतिगृहादम्बरादम्बुधेर्वा धारा निर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां
धारानिर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां तेषां भूमेर्धनपतिगृहात् अम्बरादम्बुधेर्वा धारानिर्यान्त्यधिकमधिकं लैपटॉप वाञ्छितानां वसूनां यहाँ योगारम्भत्वरति मनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिहये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहात् अम्बरादम्बुधेर्वा धारानिर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां आर्तत्राणव्रतिभिरमृतार् आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः अम्भोजानाम् उशतिमिषताम् अन्तरङ्गैरपाङ्गैः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्याम् अहमहमिकां तन्वते सम्पदोघाः योगारम्भस्त्वरति मनसो त्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिहये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहात् अम्बरादम्बुधेर्वा धारानिर्यान्त्यधिकमधिकं वाञ्छितानां वसूनाम्। एक सेकेंड एक सेकेंड रुक जाओ, मैं सेव्ड मैसेजेस में डाल रही हूँ। जाता कांक्षा जननी युवयोः अच्छा ऊरी कर्तुं कुशलमखिलम् ಇಲ್ಲ ಶ್ರೇಯಸ್ಕಾಮಾಃ ಕಮಲನಿಲಯೇ श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां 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 चूडापीडं तव पदयुगं चूडापीडं तव पदयुगं चेतसाधारयन्तः चूडापीडं तव पदयुगं चेतसाधारयन्तः श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां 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 चूडापीडं तव पदयुगं चेतसाधारयन्तः छत्रच्छाया सुभगशिरसः चामरस्मेरपार्श्वाः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः छत्रच्छाया सुभगशिरसा शिरसश्चामर छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः
छत्रच्छाया शिरसश्चामरश्मेरपार्श्वाः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः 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 श्लाघाशब्द श्लाघाशब्दश्रवणमुदिताः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति स्रग्विणः सञ्चरन्ति स्रग्विणः सञ्चरन्ति स्रग्विणः सञ्चरन्ति छाया श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति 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 छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति छत्रच्छाया चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदितः स्रग्विणः सञ्चरन्ति मुदिताः स्रग्विणः सञ्चरन्ति योगारम्भस्त्वरितमनसो श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति योगारम्भस्त्वरितमनसा युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहादम्बरादम्बुधेर्वा धारा निर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमेर्भूमेर्धनपतिगृहादम्बरादम्बुधेर्वा धारा निर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् ऊरीकर्तुं कुशलमखिलं जेतुमादीमरातीन् ऊरीकर्तुं कुशलमखिलं
दूरीकर्तुं कुशलमखिलं चेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं दूरीकर्तुं दुरितनिवहं दूरीकर्तुं दुरितनिवहं दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् त्यक्तुमाद्यामविद्यां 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 दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् त्यक्तुमाद्यामविद्यां दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्यां दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्यां दूरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् दूरीकर्तुं कुशलमखिलं चेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् दूरीकर्तुं कुशलमखिलं चेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् दूरीकर्तुं कुशलमखिलं चेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजनन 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 ग्रामसीमान्तरेखाम् ग्रामसीमान्तरेखां ग्रामसीमान्तरेखां ग्रामसीमान्तरेखाम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखां रेखाम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो आलम्बन्ते विमलमनसो आलम्बन्ते विमलमनसो आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते विष्णुकान्ते दयान्ते विष्णुकान्ते दयान्ते विष्णुकान्ते दयान्ते आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् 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 आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते दूरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते दूरीकर्तुं कुशलमखिलं चेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते दूरीकर्तुं दूरीकर्तुं कुशलमखिलं चेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते दूरीकर्तुं कुशलमखिलं चेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते योगारम्भस्त्वरितमनसो युष्मदैकान्त्ययुक्तम् धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायाम् तेषां भूमेर्धनपतिगृहालम्बरालम्बुधेर्वा धारा निर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः
छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघा शब्दश्रवणमुदितास्रग्विणः सञ्चरन्ति ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिगजनग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिहये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहादम्बरात् अम्बुधेर्वा धारा निर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः सृग्विणः सञ्चरन्ति दूरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षा जननि युवयोः जाताकाङ्क्षा जननि युवयोः जाताकाङ्क्षा जननि युवयोः जाताकाङ्क्षा जननि युवयोः एकसेवाधिकारे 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 जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीढं विभवमखिलं मायालीढं विभवमखिलं मायालीढं विभवमखिलं मायालीढं विभवमखिलं मन्यमानास्तृणाय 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 मायालीढं विभवमखिलं मन्यमानास्तृणाय मायालीढं विभवमखिलं मन्यमानास्तृणाय मायालीढं विभवमखिलं मन्यमानास्तृणाय मायालीढं विभवमखिलं मन्यमानास्तृणाय जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे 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 मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीत्यै विष्णोस्तव च कृतिनः प्रीत्यै विष्णोस्तव च कृतिनः प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते प्रीतिमन्तो भजन्ते प्रीतिमन्तो भजन्ते प्रीतिमन्तो भजन्ते प्रीत्यै विष्णोस्तव च कृतिनः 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 प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलम् वेलाभङ्गप्रशमनफलं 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 वैदिकं धर्मसेतुं वैदिकं धर्मसेतुं वैदिकं धर्मसेतुं वैदिकं धर्मसेतुं वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं
प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृण प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं चाताकाङ्क्षा जननिवयोरेकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं जाताकाङ्क्षा जननयुवयोरेकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं धत्ते मायां योगारम्भस्त्वरितमनसो योगारम्भस्त्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहाद् अम्बराद् अम्बुधेर्वा धारानिर्यान्त्यहमहमिकां वाञ्छितानां वसूनां श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्लग्विणः सञ्चरन्ति पूरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं सेवे देवि त्रिदशमहिळा सेवे देवि त्रिदशमहिळा सेवे देवि त्रिदशमहिळा सेवे देवि त्रिदशमहिळा मौळिमालार्चितं ते मौळिमालार्चितं ते मौळिमालार्चितं ते मौळिमालार्चितं ते सेवे देवि त्रिदशमहिळा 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 मौळिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सिद्धिक्षेत्रं शमितविपदां सिद्धिक्षेत्रं शमितविपदां सिद्धिक्षेत्रं शमितविपदां सम्पदं पादपद्मं सम्पदां पादपद्मं सम्पदां पादपद्मं सम्पदां पादपद्मं सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नीशन्निमितशिरसो यस्मिन्नीशन्निमितशिरसो नमितशिरसो यस्मिन्नीशन्नमितशिरसो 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 यापयित्वा शरीरं यापयित्वा शरीरं यापयित्वा शरीरं यापयित्वा शरीरं यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरं यस्मिन्निमशो यस्मिन्नीशन्नमित
यस्मिन्नेषन्नमितशिरसो यापयित्वा शरीरं यस्मिन्नेषन्नमितशिरसो यापयित्वा शरीरं यस्मिन्नीशो यस्मिन्नीषन्नमितशिरसो यापयित्वा शरीरं यस्मिन्नीषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि तपदे वर्तिष्यन्ते वितमसि पदे वर्तिष्यन्ते वितमसि पदे वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः वासुदेवस्य धन्याः वासुदेवस्य धन्याः वासुदेवस्य धन्याः वर्तिष्यन्ते वितमसि पदे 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 वासुदेवस्य धन्याः यस्मिन्नीषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः नमितशिरसो यस्मिन्नीषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः Very good. यस्मिन्नीषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः यस्मिन्नीषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सेवे देवि त्रिदशमहिळामौळिमालार्चितन्ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नीषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सेवे देवि त्रिदशमहिळामौळिमालार्चितन्ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नेषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सेवे देवि त्रिदशमहिळामौळिमालार्चितन्ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नेषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सेवे देवि त्रिदशमहिळामौळिमालार्चितन्ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नेषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः धत्ते योगानि योगारम्भ योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमेऽर्थनपतिगृहादम्बरादम्बुधेर्वा धारानिर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति दूरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजनग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते चाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसूसेतुं सेवे देवि त्रिदशमहिळामौळिमालार्चितन्ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नीषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितदयैः सानुप्रासप्रकटिदयैः
प्रकटितदयैः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः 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 सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः सानुप्रासप्रकटितदयैः प्रकटितदयैः सान्द्रवात्सल्यदिग्धैः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धा अम्बस्निग्धैः अम्बस्निग्धैः अमृतलहरी अम्बस्निग्धैरमृतलहरी अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः लब्धसब्रह्मचर्यैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः अम्बस्निग्धैरमृतलहरी सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः प्रकटितदयैः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः धर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् धर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् घर्मेतापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैः आकिञ्चन्यग्लपितमनघैः आर्द्रयेथाः कटाक्षैः आकिञ्चन्यग्लपितमनघैरार्द्रयेथाः कटाक्षैः धर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्द्रयेथाः कटाक्षैः तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्द्रयेथाः कटाक्षैः घर्मेतापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्द्रयेथाः कटाक्षैः घर्मेतापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्द्रयेथाः कटाक्षैः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मेतापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्द्रयेथाः कटाक्षैः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः
धर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्दयेथाः कटाक्षैः सेवे देवि त्रिदशमहिडामौलिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितदयैः सान्द्रवात्सान्द्रवात्सल्यैर्दिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्दयेथाः कटाक्षैः सम्पद्यन्ते भवभयतमीभानवः सम्पद्यन्ते भवभयतमीभानवः सम्पद्यन्ते भवभयतमीभानवः सम्पद्यन्ते भवभयतमीभानवः भानवस्त्वत्प्रसादात् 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 सम्पद्यन्ते भवभयतमीभानवस्त्वत्प्रसादात् सम्पद्यन्ते भवभयतमीभानवस्त्वत्प्रसादात् सम्पद्यन्ते भवभयतमीभानवस्त्वत्प्रसादात् सम्पद्यन्ते भवभयतमीभानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भावाः सर्वे भगवति हरौ भावाः सर्वे भगवति हरौ भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः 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 भावाः सर्वे भगवति हरौ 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 भक्तिमुद्वेलयन्तः सम्पद्यन्ते भवभयतमीभानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः सम्पद्यन्ते भगवति भवभयतमी सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वामहमिह यतः याचे किं त्वाम् अहमिह यतः याचे किं त्वामहमिह यतः याचे किं त्वाम् अहमिह यतः शीतलोदारशीला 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 याचे किं त्वामहमिह यतः शीतलोदारशीला याचे किं त्वाम् अहमिह यतः शीतलोदारशीला याचे किं त्वाम् अहमिह यतः शीतलोदारशीला याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां भूयो भूयो दिशसि महतां भूयो भूयो दिशसि महतां भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् मङ्गलानां प्रबन्धान् मङ्गलानां प्रबन्धान् मङ्गलानां प्रबन्धान् भूयो भूयो दिशसि महतां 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 मङ्गलानां प्रबन्धान् याचे किं त्वामहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् याचे किं त्वाम् अहमिह यतः शीतलोदारशीला
भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वामहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् सम्पद्यन्ते भवभयतमीं भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुत्पेलयन्तः याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मे तापत्रय विरचिते गाढतप्तं क्षणं माम् आर्द्रयेथाः कटाक्षैः सम्पद्यन्ते भवभयतमी भानवस्तुत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुत्पेलयन्तः याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवि त्वमसि भगवन् माता देवि त्वमसि भगवन् माता देवि त्वमसि भगवन् माता देवि त्वमसि भगवन् वासुदेवः पिता मे वासुदेवः पिता मे वासुदेवः पिता मे वासुदेवः पिता मे माता देवि त्वमसि भगवन् वासुदेवः पिता मे माता देवि त्वमसि भगवान् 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 वासुदेवः पिता मे जातः सोऽहं जननि युवयोः जातः सोऽहं जननि युवयोः जातः सोऽहं जननि युवयोः जातः सोऽहं जननि युवयोः एकलक्ष्यं दयायाः एकलक्ष्यं दयायाः एकलक्ष्यं दयायाः एकलक्ष्यं दयायाः जातः सोऽहं जननि युवयोरेकलक्ष्यं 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 दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया दत्तो युष्मत्परिजनतया दत्तो युष्मत्परिजनतया दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं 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 दत्ते दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल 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 स्मेरवक्त्राविभासी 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 किं ते भूयः प्रियमिति किल स्मेरवक्त्राविभासी किं ते भूयः प्रियमिति किल स्मेरवक्त्राविभासी किं ते भूयः प्रियमिति किं ते भूयः प्रियमिति किल स्मेरवक्त्राविभासी
किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किन्ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि दत्तो युष्मत्परिजनतया देशिकैरप्यसस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि माता देवी त्वमसि भगवन् वासुदेवः पिता मे वासुदेवः जातस्सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किन्ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि माता देवत्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि माता देवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि सानुप्रासप्रकटितयै सान्द्रवत्वात्सल्यदिग्धैः लहरीलब्धब्रह्मचर्यैः घर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्द्रयेथाः कटाक्षैः सम्पद्यन्ते भवभयप्तमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धां माता देवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानामविकलनिधिः कल्याणानाम् अविकलनिधिः कल्याणानाम् अविकलनिधिः कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा कापि कारुण्यसीमा कापि कारुण्यसीमा कापि कारुण्यसीमा कल्याणानामविकलनिधिः कापि कारुण्यसीमा कल्याणानामविकलनिधिः कापि कारुण्यसीमा कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां नित्यामोदा निगमवचसां नित्यामोदा निगमवचसां नित्यामोदा निगमवचसां मौलिमन्दारमाला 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 नित्यामोदा निगमवचसां मौलिमन्दारमाला नित्यामोदा निगमवचसां मौलिमन्दारमाला नित्यामोदा निगमवचसां मौलिमन्दारमाला नित्यामोदा निगमवचसां मौलिमन्दारमाला कल्याणानामविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सम्पद्दिव्या मधुविजयिनः सम्पद्दिव्या मधुविजयिनः सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सन्निधत्तां सदा मे सन्निधत्तां सदा मे सन्निधत्तां सदा मे
सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवन सैषा देवी सकलभुवन सैषा देवी सकलभुवन सैषा देवी सकलभुवन प्रार्थना कामधेनुः प्रार्थना कामधेनुः प्रार्थना कामधेनुः प्रार्थना कामधेनुः सैषा देवी सकलभुवन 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 प्रार्थना कामधेनुः सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवन सैषा देवी सैषा देवी सकलभुवन प्रार्थना कामधेनुः सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सैषा देवी सकलभुवन प्रार्थना कामधेनुः ಎಂತಿಗೆ ಮೂನಿಗೆ ಹೋಯ್ಟ ಕಲ್ಯಾಣ ಓಕೆ कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौळिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः कल्याणानाम् सम्पत् सानुप्रास प्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैः अरे सानुप्रास प्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्द्रयेथा कटाक्षैः सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वाम् इह यत शीतलोदारशीला भूयो भूयो दिशति महतां मङ्गलानां प्रबन्धान् माता देवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौळिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः उपचितगुरुभक्तेः उत्थितं वेङ्कटेशात् उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां कल्पमानं प्रजानां उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात्
कलिकलुषनिवृत्त्यै कल्पमानं प्रजानाम् उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानाम् उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानाम् उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानाम् उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानाम् सरसिजनिलयायाः सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति सकलकुशलसीमाः सार्वभौमा भवन्ति वाह। सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति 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 गुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानाम् सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति कल्याणानामविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाना सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति प्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्धसब्रह्मचर्यैः घर्मेतापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्द्रयेथाः कटाक्षैः सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात्
भावाः सर्वे भगवति हरौ भक्तिमद्मुद्वेलयन्तः याचे किं त्वां मिहयत शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननी युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्राविभासि कल्याणानामविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमविवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा ते सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिलकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रमेतत्पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या एन्नाச்சு धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्यां सिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं एकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वां पुष्पलावर्तकाद्यैः क्लप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः आलोक्य त्वाममृतसहजे विष्णुपक्षस्थलस्थां शापाक्रान्ताः शरमगमन् सावरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्प्रकाशैः सर्वाकारस्थिरसमुदयां सर्वाकारस्थिरसमुदायां सम्पदं निर्विशन्ति आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः अम्भोजानाम् उषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्याम् अहमहमिकां तन्वते सम्पदोघाः योगारम्भत्वरितमनसो युष्मरैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहादम्बरादम्बुधेर्वा धारानिर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः श्रग्विणः सञ्चरन्ति ऊरीकर्तुं कुशलमखिलं
जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतमन्तो भजन्ते वेलाभङ्गप्रशमनफलम् वैदिकं धर्मसेतुं सेवे देवि त्रिदश महिला मालार्चितन्ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्निमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते मितमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः धर्मे तापत्रयविरचिते गाढतप्तं क्षणं आकिञ्चन्यग्लपितमनघैरार्द्रयेथाः कटाक्षैः सम्पद्यन्ते भवभयतमी भानवस्पत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्राविभासी कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रमेतत् पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यगुरवे सन्निधत्तां सदा हृदि। श्रीमते रामानुजाय नमः। ॐ